सुन्दरकाण्डं 57th सर्गा सप्तपञ्चाशः सर्गः उत्तरतीरप्राप्तिः। आप्लुत्य च महावेगः पक्षवानिव पर्वतः स चन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिष्यश्रवणकादम्बम् अभ्रशैवालशाद्वलं पुनर्वसुमहामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातिहंसविलोलितं वातसङ्घातजातोर्मी चन्द्रांशुशिशिराम्बुमत् भुजङ्गयक्षगन्धर्वप्रबुद्धकमलोत्पलं हनुमान्मारुतगतिः महानौरिव सागरम् अपारम् अपरिश्रान्तः पुप्लुवे गगनार्णवम् ग्रसमान इवाकाशं तारादीपम् इवोलिखन् हरन्निवसनक्षत्रं गगनं सार्कमण्डलम् मारुतस्यात्मजः श्रीमान् कपिलव्योमचरो महान् अपारम् अपरिश्रान्तः शाम्बुदिं समगाहत हनुमान् मेघजालानि विकर्षन्निव गच्छति पाण्डुरारुणवर्णानि नीलमाञ्जिष्टकानि च हरितारुणवर्णानि महाव्राणि च काशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते विविधाभ्रगणापन्न गोचरो धवलाम्बरः दृश्यादृश्यतनुर्वीरः तदा चन्द्रायतेऽम्बरे तार्क्ष्यायमानो गगने बभासे वायुनन्दनः धारयन्मेघवृन्दानि निष्पतंश्च पुनः पुनः नदन्नादेन महता मेघस्वनमहास्वनः प्रवरान् राक्षसान् हत्वा नाम विश्राव्य चात्मनः आकुलां नगरीं कृत्वा व्यतयित्वा च रावणम् अर्दयित्वा बलं घोरं वैदेहीम् अभिवाद्य च आजगाम महातेजाः पुनर्मध्येन सागरं पर्वतेन्द्रं सुनाभं च समुपस्पृश्य वीर्यवान् ज्यामुक्त इव नाराचो महावेगोऽभ्युपागतः स किञ्चित् अनुसम्प्राप्तः समालोक्य महागिरिं महेन्द्रं मेघसङ्काशं ननादहरिपुङ्गवः स पूरयामास कपिः दिशो दश समन्ततः नदन्नादेन महता मेघस्वनमहास्वनः सतं देशमनुः प्राप्तः सुहृद्दर्शनलालसः ननादहरिशार्दूलः लाङ्गूलं चाप्यकम्पयत् तस्य नानद्यमानस्य सुपर्णचरिते पति फलतीवास्य घोषेण गगनं सार्कमण्डलम् एतु तत्रोत्तरे तीरे समुद्रस्य महाबलाः पूर्वं संविष्टिता शूरा वायुपुत्रदृदृक्षवः महतो वायुनुन् अस्य तोयदस्येव गर्जितं शुश्रुवुस्ते तदा घोषम् उरुवेगं हनुमतः ते दीनमनसः सर्वे शुश्रुवुकाननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्यनिनदोपमम् निशम्य नदतो नादं वानरास्ते समन्ततः बभूवुरुत्सुका सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवान् स हरिश्रेष्ठः
प्रीतिसंहृष्टमानसः उपामन्त्र्य हरीन् सर्वान् इदं वचनमब्रवीत् सर्वदा कृतकार्योऽसौ हनुमानात्र संशयः न हि अस्या कृतकार्यस्य नाद एवं विधो भवेत् तस्य बाहुरुवेगं च निनादं च महात्मनः निशम्य हरयो हृष्टाः समुत्पेतुस्ततस्ततः तेन गाग्रान्नगाग्रानि शिखराच्छिखराणि च प्रहृष्टा समपद्यन्त हनुमन्तं दिदृक्षवः श्रीहरये नमः जानकीकान्तस्मरणं जय जय राम राम